ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। तत्र वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितप्रकरणे वयं भवामः। तद्धितप्रकरणे अपि अस्माभिः तत्र अपत्यादिविकारार्थसाधारणप्रत्ययाः इति अपत्यप्रकरणस्य रूपं प्रकरणं यदस्ति तस्य समापनं गतपाठे कृतं। तस्य च चतुर्थः पाठः, अन्तिमः पाठः, गतपाठः प्रवृत्तः। तत्र अस्माभिः स्थाम्नोकारः इति वार्तिकमादाय सर्वादौ विचारः तत्र कृतः। तत्र नाम अप्रत्ययः तत्र पठितः, अणः अपवादरूपः। अश्वत्थामः इति रूपं साधितं। तत्र भवार्थे तु लुग्वाच्यः इति वार्तिकान्तरं पठितं। नाम भवार्थे गम्यमाने तु अणः यः अपवादः अ इति तस्य लुग् वक्तव्यः इति अस्माभिः पठितं। ततः परं वार्तिकान्तरं पठितं लोम्नोपत्येषु बहुष्वकारः इति। नाम लोमनिति शब्दान्तात् तत्र अपत्यार्थे गम्यमाने बहुवचने तत्र अकारप्रत्ययः भवति। अतः उडुलोमाः इति रूपम् अस्माभिः तत्र बहुवचने साधितम्। एकवचने तु औडुलोमिः, द्विवचने औडुलोमी, परन्तु बहुवचने तु तस्य अकारप्रत्ययान्ततया अकारान्तता सिद्ध्यति। अतः एकवचने द्विवचने हरिवत् रूपाणि भवन्ति, बहुवचने तु रामवत् रूपाणि भवन्ति इति अस्माभिः कश्चन विशेषः अत्र लोमनशब्दान्तस्य दृष्टः। ततः परं तत्र सर्वत्र गोरजादिप्रसङ्गे यत् इति वार्तिकं पठितं। तत्र तदेव नाम यत्र यत्र गोशब्दात् परतः अजादिप्रत्ययस्य प्रसङ्गः वर्तते तत्र तम् अजादिप्रत्ययं प्रबाध्य यत् इति प्रत्ययः एव भवतु इति तत्र एतेन वार्तिकेन उच्यते। अतः गव्यम् इति रूपम् अस्माभिः साधितं। ततः परं तत्र प्रत्युदाहरणानि अपि दृष्टानि, गोरूप्यं, गोमयम् इत्यादीनि। तत्र अजादिप्रत्ययः परतः नास्ति इति कृत्वा रूप्यप्रत्ययं मयट् च प्रबाध्य तत्र नाम यत् प्रत्ययः न प्रवर्तते इति। ततः परम् उत्सादिभ्यो इति सूत्रम् अस्माभिः पठितं। तत्र च रूपं साधितम् औत्सः इति। तत्र उत्से भवः इत्यादिषु अर्थेषु तत्र अञन्तत्वात् औत्सः इति रूपं साधितं। तत्र अणः अपवादरूपः एषा व्यवस्था दृष्टा। ततः अन्ते वार्तिकं दृष्टम् अग्निकलिभ्यां ढग्वक्तव्यः इति। तेन च तत्र आग्नेयं, कालेयम् इत्यादीनि रूपाणि अस्माभिः प्राग्दीव्यतीयेषु अर्थेषु ढक्प्रत्ययस्य प्रयोगद्वारा साधितानि। एवञ्च तत्र तद्धितेषु प्रथमम् इदं प्रकरणम् अपत्यादिविकारसाधारणप्रत्ययात्मकम् अस्माभिः उपसंहृतम्। इदानीम् अद्य तावत् वयं अपत्याधिकारप्रकरणस्य आरम्भं कुर्मः। अतः सर्वादौ किं कथयति, अथापत्याधिकारप्रकरणम् इति। नाम प्राग्दीव्यतीयेषु एव इदं तत्र अपत्याधिकारप्रकरणम् अन्तर्भवति। अतः अत्र तदेव नाम अपत्यादिषु अर्थेषु गम्यमानेषु प्रकृते तत्र प्रत्ययविधानम् अग्रे करिष्यते।
पूर्वं यथा व्यवस्था स्मृता सापि बुद्धौ स्थापनीया। नाम प्राग्दीव्यतोण् इति, नाम प्राग्दीव्यतीयेषु अर्थेषु अर्थः नाम अण् इति प्रत्ययः भवति। तेषु च अर्थेषु तत्र अपत्यार्थोऽपि उक्तः वर्तते। अतः विशेषेण अस्मिन् प्रकरणे तत्र अपत्यार्थमादाय चर्चा करिष्यते। एवञ्च प्रकृते अस्य प्रकरणस्य नाम अपत्याधिकारप्रकरणस्य एषः प्रथमः पाठः आरब्धः भवति। तत्र अस्माभिः प्रथमतया सूत्रं पठिष्यते यत् तत् सूत्रं भवति एवम्। स्त्रीपुंसाभ्यां नैस्नयुं भवनात् इति। तत्र च पदच्छेदः द्रष्टव्यः। अत्र स्त्रीपुंसाभ्याम् इति एकं पदं वर्तते। पञ्चमी विभक्तेः द्विवचनान्तम् इदं पदं भवति। ततश्च नैस्नयुम् इति पदान्तरं भवति। प्रथमाविभक्तेः द्विवचनान्तं तद्भवति। भवनात्, भवनात् इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। समीचीनं। तत्र स्त्रीपुंसाभ्याम् इत्यत्र इतरेतरयोगद्वन्द्वसमासो वर्तते। स्त्री च पुमांश्च, स्त्री च पुमांश्च स्त्री पुंसौ, ताभ्यां स्त्री पुंसाभ्याम् इति अत्र इतरेतरयोगद्वन्द्वः भवति। नञ्च पुनः अग्रिमं पदं नञ्स्नयुं, तत्रापि इतरेतरयोगद्वन्द्वः एव। नञ्च स्नञ्च नञ्स्नयुम् इति। प्राग्दीव्यतोण् इत्यतः प्राग् इत्यनुवर्तते तद्धिताः। प्राग्दीव्यतः, सत्यं, ततः प्राग् इत्यनुवर्तते, दीव्यतः इति नानुवर्तते। तद् वक्ष्यते अग्रे। तद्धिताः इत्यस्य अधिकारः वर्तते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वेपि अत्र लभ्यन्ते। भवतु, इदानीं व्याख्यानं प्रविशामः। पदच्छेदं विधाय सामान्येन अनुवृत्तिं च विचिन्त्य व्याख्याता कथयति अथापत्याधिकारो निरूप्यते। नाम अपत्याधिकारः इदानीं निरूप्यमाणः वर्तते इति। उक्तमेव यथा पूर्वं, यद्यपि अत्र तस्यापत्यम् इति सूत्रं तु अग्रे आगमिष्यति, परन्तु तदेव वयं जानीमः यत् अस्माभिः काचित् विशिष्टा व्यवस्था अत्र तद्धितेषु पठ्यमाना वर्तते। किञ्च ग्रन्थकारेण अष्टाध्यायीक्रमम् आश्रित्य एव अत्र विवेचनं क्रियमाणं वर्तते। अतः तत्र किमर्थम् अत्रैव तस्यापत्यं येन साक्षात् तत्र अपत्यार्थः उक्तः वर्तते, तद् अत्रैव कुतः न पठितं, केभ्यश्चित् सूत्रेभ्यः अग्रे कुतः पठितम् इति स्पष्टताः अग्रे अग्रे अचिरेण एव भवतां भविष्यन्ति। नाम अष्टाध्यायीक्रममाश्रित्य एव अत्र प्रायशः सूत्राणां व्याख्यानं तद्धितप्रकरणे कृतं वर्तते इति मया पूर्वम् उक्तमेव। कदाचित् क्वचित् किञ्चित् भेदः अथवा व्यत्यासः कदाचित् स्यात्, यदि तर्हि तत्रैव द्रक्ष्यामः। भवतु, अग्रे कथयति स्त्रीपुंसाभ्यां, नाम तत्र सूत्रम् अस्माभिः पठितम्। अग्रे कथयति भवनशब्देन धान्यानां भवने क्षेत्रे खञ् इति सूत्रं विवक्षितम्। तत्र पाठभेदः वर्तते। भवनशब्दैकदेशेन इति पादटिप्पण्यां सम्पादकः लिखति, पुस्तकसम्पादकः लिखति। भवनशब्दैकदेशेन नाम तत्र धान्यानां भवने क्षेत्रे खञ् इत्यत्र भवनशब्दः यः वर्तते एकदेशरूपः, एवं खलु, तेन धान्यानां भवने क्षेत्रे खञ् इति सूत्रं विवक्ष्यते इति। धान्यानां भवने क्षेत्रे खञ् इति तत्र
सूत्रं क्व अष्टाध्याय्यां भवति इति अस्माभिः ज्ञातव्यं। पञ्चमाध्यायः वर्तते, द्वितीयः पादः वर्तते, तस्य च प्रथमं तत्र भवति सूत्रं। समीचीनं। किं? धान्यानां भवने क्षेत्रे खञ् इति। समीचीनं। तर्हि तत्र कथयति व्याख्याता अग्रे। प्राग्दीव्यतः इत्यतः प्राक् इत्यनुवर्तते। धान्यानां भवने क्षेत्रे खञ् क्व अस्ति इति अस्माकं बुद्धौ अस्ति। पञ्चमाध्यायः द्वितीयः पादः प्रथमं च सूत्रं। समीचीनं। प्राग्दीव्यतः इत्यतः प्राग् इत्यनुवर्तते। समीचीनं। तदाह किमाह धान्यानाम् इति स्त्रीपुंसाभ्याम् इति मूले पश्यन्तु सूत्रार्थं। धान्यानां भवने इत्यतः प्राक् अर्थेषु, नाम ततः पूर्वं ये ये अर्थाः परिगणिताः तेषु अर्थेषु स्त्रीपुंसाभ्यां क्रमात् नञ् स्तः इति। समीचीनं। नाम स्त्री इत्यस्मात् शब्दात् नञ् प्रत्ययः भवति, पुंस् इत्यस्मात् शब्दात् तत्र स्नै इति प्रत्ययः भवति। परन्तु अत्र अस्य किञ्चित् सीमा अधिकः वर्तते, नाम परिधि, नाम अवधिः अस्य तत्र प्राग्दीव्यतोण इति अधिकारापेक्षया अग्रे विद्यमानान् अर्थान् अपि एषः गृह्णाति। प्राग्दीव्यतोण इति कुत्र उक्तं? क्व प्राग्दीव्यतोण इत्यस्य अधिकारः क्व यावत् वर्तते तेन दीव्यति खनति चेति जितं। तत् क्व वर्तते? चतुर्थाध्यायस्य चतुर्थपादस्य द्वितीयं तत् सूत्रं वर्तते। समीचीनं। स्त्रीपुंसाभ्यां नञ् स्नयोः इति सूत्रं क्व वर्तते? चतुर्थाध्यायस्य प्रथमपादस्य 87तमं सूत्रं वर्तते। समीचीनम्। अतः नाम प्राग्दीव्यतीयाः ये अर्थाः वर्तन्ते ते तु अस्य अधिकारे अन्तर्भवन्त्येव। भवनात् पूर्वं तावत्पर्यन्तं ये अर्थाः उक्ताः तेषाम् अपि अत्र ग्रहणं भविष्यति, परन्तु न तावन्तः एव, ततः अपि अग्रे। कुतः? यतः भवनात् इत्युक्तं, नाम भवनात् पूर्वं। अतः चतुर्थाध्यायस्य चतुर्थपादादपि अग्रे पञ्चमाध्यायस्य द्वितीयपादस्य प्रथमं सूत्रं यद् वर्तते ततः पूर्वं नाम पञ्चमाध्यायस्य प्रथमः पादः अपि अत्र अन्तर्भवति। ततः पूर्वं ये अर्थाः उक्ताः वर्तन्ते तेषु अर्थेषु स्त्री अपि च पुंस् इति आभ्यां शब्दाभ्याम् एतौ प्रत्ययौ भवतः। परन्तु अयम् अधिकारः विशेषेण, नाम यः पञ्चमाध्यायपर्यन्तः यः अधिकारः वर्तते सः अधिकारः विशेषेण द्वयोः एव शब्दयोः कृते अत्र उपनिबद्धः वर्तते, स्त्री अपि च पुंस इति। समीचीनं। प्राग्दीव्यतीयाः तु तेषु अर्थे तस्मिन् अन्तर्भूताः एव अर्थाः, परन्तु ततोपि अधिकाः, नाम पञ्चमाध्यायस्य प्रथमपादे ये अर्थाः उक्ताः सन्ति तेषु अर्थेषु विवक्षितेषु स्त्री इति शब्दात् कः प्रत्ययः कर्तव्यः, पुंस इति शब्दात् च कः प्रत्ययः कर्तव्यः इति विवक्षायां जाता इति तत्र जिज्ञासायां जातायां तत्र स्नै अपि च स्नै इति प्रत्ययः क्रमशः स्त्री शब्दात् नै, पुंसशब्दात् च स्नै प्रत्ययः कर्तव्यः इति अत्रैव विशेषेण स्त्री अपि च पुंस अनयोः शब्दयोः विषये अत्रैव स्पष्टता कर्तव्या। तत्रैव तस्यापत्यम् इत्यपि अर्थः भवति। यमर्थमादाय वयं प्राधान्येन एतत् प्रकरणं पठन्तः स्मः, अपत्याधिकारप्रकरणम् इति। अतः स्त्रीशब्दात् अपत्यार्थे अथवा पुंसशब्दात् अपत्यार्थे प्रत्ययः यदि विधातव्यः तर्हि स्त्रीशब्दात् तत्र नञ् प्रत्ययः, पुंसशब्दात् तत्र स्नै प्रत्ययः एव विधातव्यः इति अर्थः फलति। किञ्च न केवलं ततः धान्यानां भवने क्षेत्रे खञ् इत्यतः पूर्वं न केवलः
अपत्यार्थः एव वर्तते। अन्ये बहवः अर्थाः तत्र सन्ति, तेषु सर्वेषु अपि अर्थेषु आभ्यां शब्दाभ्यां नञ्स्नयौ भवतः इति तत्र सूत्रस्य अर्थः सुष्ठुतया बुद्धौ स्थापनीयः। ततः अग्रे स्पष्टताः सर्वाः भवन्ति। अस्तु, स्त्रीपुंसाभ्याम् इति अकारान्तवत् रूपं कथं, नाम यथा रामशब्दस्य रामाभ्याम् इति भवति, तद्वत् स्त्रीपुंसाभ्याम् इति प्रयोगः कथं युज्यते इति चेत् तत्र कथयति अग्रे। अचतुर इत्यच् अस्माभिः तत्र अचतुर्विचतुर सुचतुर स्त्रीपुंस अनडुहृक् इत्यादि सूत्रे पूर्वं स्त्रीपुंस इति शब्दः अजन्तः साधितः समासान्तेषु वयं जानीमः। अतः सः नास्माकं कृते नूतनः विषयः। अतः अत्र समासान्त अचप्रत्ययद्वारा अचप्रत्ययम् आश्रित्य अत्र उभयोः द्वयोः अपि निर्देशः कृतः वर्तते। अचतुर्विचतुर सुचतुर पुंसधेन् नडुहृक्सामवाङ् इत्यादिना सूत्रेण। अस्तु, अग्रे कथयति स्त्रीशब्दात् पुंस् शब्दाच्च इत्यर्थः। नाम स्त्रीशब्दात् नै पुंसशब्दाच्च स्नै यथासङ्ख्यमनुदेशस्समानाम् इत्यनया परिभाषया अत्र यथासङ्ख्यं सम्बन्धः भवति इत्यर्थः। समीचीनम्। अस्तु, अग्रे उदाहरणं प्रस्तौति। स्त्रयीणः इति स्त्रियाः अपत्यम् इति अर्थस्तु अस्ति एव तत्र धान्यानां भवने क्षेत्रे खञ् इत्यतः पूर्वं स्त्रीषु भवः इत्यपि अर्थः तत्र वर्तते। स्त्रीणां समूहः इत्यपि तत्र अर्थः वर्तते। अतः धान्यानां भवने क्षेत्रे खञ् इत्यादिषु अर्थेषु विवक्षितेषु अन्येपि अर्थाः भवितुम् अर्हन्ति। स्त्रीशब्दात् कः प्रत्ययः? नै इति प्रत्ययः। का स्थितिः जायते? स्त्री नै इति। नै इति ङित् वर्तते, अतः ङित् प्रत्यये परतः वृद्धिः भवति। तत्र अचाम् आदेः अचः इति वयं जानीमः। अतः तत् कथयन्नस्ति अग्रे वृद्धिः, नाम तद्धितेष्वचामादेः इत्यनेन वृद्धिः। अतः स्त्री इत्यत्र विद्यते यः ई इति अच्, तस्य ऐ इति वृद्धिः जायते। अतः स्त्रयी न। तदनन्तरं कथयति णत्वं, नाम अत्र तदेव अट्कुप्वाङ्मं व्यवायेपि इत्यनेन णत्वं भवति। स्त्रयीण तत्र सु सस्यऋत्वे विसर्गे सति स्त्रयीणः इति प्रयोगः भवति सिद्धः। समीचीनम्। ततः अग्रिमं प्रयोगं पश्यन्तु। पौंस्नः इति वर्तते। तत्रापि विग्रहाः विभिन्नान् अर्थान् आदाय सम्भवन्ति। अपत्यार्थस्तु प्राधान्येन तत्र चर्चनीयः एव। कुतः? यतः अपत्याधिकारप्रकरणं वयम् आरब्धवन्तः स्मः। अतः अपत्याधिकारः क्व यावत् भवति, कानि सूत्राणि तस्मिन् अन्तर्भवन्ति इति तत्र तस्यापत्यम् इत्यत्र स्फुटीभविष्यति। समीचीनम्। परन्तु सद्यः बुद्धौ इदं स्थापयन्तु यत् प्राग्दीव्यतीयेषु अर्थेषु अपि च तत्र किमेतदुच्यते, अस्माकं धान्यानां भवने क्षेत्रे खञ् ततः पूर्वमेव तस्यापत्यमिति अन्तर्भवति। साक्षात् कानिचन सूत्राणि पठिष्यामः, ततः परं तत् सूत्रम् आगमिष्यति अत्रैव। यथा स्त्रीपुंसाभ्यां नञ्स्नयोः भवनात् अष्टाध्यायीं पश्यन्तु। द्विगोर्लुगनपत्ये गोत्रे लुगचि यूनि लुकु फक्फिञोरन्यतरस्यां तस्यापत्यम् इत्यत्र आगमिष्यति। तत्र तदेव अपत्याधिकारस्य तत्र अर्थः अपि नाम अधिकारो नाम अपत्याधिकारः क्व यावत् इत्यपि अस्माभिः ज्ञातं भविष्यति। भवतु। तर्हि परन्तु तदेव अपत्याधिकारार्थस्य नाम अपत्यार्थस्य चर्चायाः विधानं कुर्वद्भिः अस्माभिः अत्र तत्र
आनुषङ्गिकसम्बन्धवशात् अन्येपि अर्थाः अत्र चर्चिताः भविष्यन्ति, परन्तु प्राधान्येन तु अपत्यार्थः एव अत्र अस्माभिः चिन्तनीयः अग्रे अग्रे अस्ति। भवतु। आं तर्हि पुंसनः इति साधनीयं खलु। कथं विग्रहः? पुंसः अपत्यम् अथवा पुंसी भवः अथवा पुंसां समूहः, एते अर्थाः तदेव सम्भवन्ति। एतेषु अर्थेषु स्वीकृत्य अत्र विग्रहः सम्भवति। कुतः? यतः धान्यानां भवनात् क्षेत्रे खञ् इत्यतः पूर्वम् एते अर्थाः समायान्ति, अन्तर्भवन्ति इत्यर्थः। अग्रे कथयति, पुंसशब्दात् स्नै तत्र स्वादिष्वसर्वनामस्थाने इति पदत्वात् संयोगान्तलोपः आदिवृद्धिः। समीचीनं। का स्थितिः जाता? पश्यन्तु। पुंस् तस्मात् कः प्रत्ययः? स्नै। स्नयः कः अवशिष्यते? स्न इति अवशिष्यते। ञकारस्य इतसंज्ञा भवति खलु। समीचीनम्। आदिवृद्धिं पश्चात् कुर्मः। किं कथयति? पदत्वात् नाम स्नै परतः पदत्वम् अस्ति खलु। कस्य? पुंस् इत्यस्य। कुतः पदत्वं वर्तते? तदेव स्वादिषु सर्वनामस्थाने इत्यनेन खलु पदत्वम् उच्यते। नाम स्वादिषु परतः, असर्वनामस्थानेषु स्वादिषु परतः विद्यमानेषु पूर्वं विद्यमानस्य पदसंज्ञा भवति इति अस्माभिः असकृत् तत्सूत्रमपि पठितं वर्तते। अतः अत्र पदत्वं यदा लभ्यते पुंस् इत्यस्य, तस्य अन्ते संयोगः भवति। कयोः मध्ये संयोगः अस्ति इति चेत् अनुस्वारसकारयोः मध्ये संयोगः वर्तते। अनुस्वारः अपि एकं व्यञ्जनम् अथवा एकं हल्, सकारः अपि एकं हल् वर्तते। यद्यपि अनुस्वारस्य तत्र स्वरधर्मः अपि वर्तते, तस्य अकारोपरि पाठात् इति तत्र योगवाहानां चर्चासमये अस्माभिः तेषां क्व पाठः भवति इति सन्धिप्रकरणादारभ्य चिन्तनं कृतं वर्तते। षर्षु अपि च अकारोपरि एतेषाम् अयोगवाहानां पाठः मन्यते। तत्र अनुस्वारोपि अस्ति एव। अतः षर्षु पाठः यदि मन्यते तर्हि तस्य हल्त्वम् अपि अस्ति एव। अतः प्रयोजनम् उद्दिश्य, व्याकरणशास्त्रगतप्रयोजनम् उद्दिश्य, लक्ष्यम् उद्दिश्य, लक्ष्यानुसारं तत्र अस्य वयं स्वरत्वं स्वीकुर्मः, अपेक्षानुसारं तत्र हल्त्वं च स्वीकुर्मः। प्रकृते हल्त्वं वर्तते यदि, तर्हि अत्र पुंस् इति पदस्य अन्ते संयोगः लभ्यते। तत्र एकः हल् अनुस्वारः, अपरः हल् सकारः। अनयोः मध्ये केनापि अचाव्यवधानं न कृतं वर्तते। अतः हलोनन्तराः संयोगः इत्यनेन संयोगसंज्ञा तत्र लभ्यते। अन्ते संयोगः अस्ति इति कृत्वा संयोगान्तस्य लोपः इत्यनेन अन्ते संयोगे विद्यमानः यः सकारः वर्तते तस्य अन्त्यस्य लोपः भवति। अतः तत्र पुंस् इत्येव पुम् इत्येव अवशिष्यते। सकारस्य तु लोपः भवति। पुं स्न खलु। स्नयः स्न इति अवशिष्यते। तस्य तदेव स्नै तत्र ञित् वर्तते। अतः व्याख्याता अग्रे कथयति, आदिवृद्धिः नाम आदिवृद्धिः भवति। पुंस् इत्यत्र विद्यमानः यः उकारः तस्य स्थाने औ इति भवति। अतः पौंस्न मेलनेन पौंस्न सु सस्यऋत्वविसर्गे सति पौंस्नः इति प्रयोगः सिद्ध्यति। समीचीनम्। अग्रे कथयति, किं कथयति? प्रत्ययसकारस्तु श्रूयते। नाम पुंस् इति शब्दस्य यः सकारः वर्तते तस्यैव संयोगान्ततया लोपः भवति। प्रत्ययस्य नाम स्नयः यः सकारः वर्तते तस्य तु श्रवणं नूनमेव भवति इत्यर्थः। कथयति, उभाभ्यामपि नै प्रत्ययस्यैव विधौ तु पुंसः सकारस्य संयोगान्तलोपे पुन्न इति स्यादिति भावः। यदि तत्र उभाभ्यां नै इत्येव प्रत्ययः कृतः, यथा स्त्रीशब्दात् नै इति प्रत्ययः कृतः, तद्वत् सः एकः एव प्रत्ययः पुंस् इति शब्दात् अपि यदि क्रियते
तर्हि का स्थितिः भविष्यति? पुंस् नै, नयः न अवशिष्यते। संयोगान्तस्य लोपः इत्यनेन पुंस् इत्यस्य सकारस्य लोपः। यतः नै अपि स्वादिप्रत्ययः वर्तते, अतः स्वादिप्रत्यये नै परतः अपि तत्र पुंस् इत्यस्य पदसंज्ञा स्यादेव खलु। अतः तस्य पदसंज्ञायां सत्यां तत्र सकारस्य लोपे सति पुन् न इत्यवस्थायां नकारस्य परसवर्णत्वात् अनुस्वारस्य परसवर्णत्वात् नकारः तत्र उपलब्धः स्यात्। पुन् न पुन्नः, पुन्नः पुन्नः इति अनिष्टः प्रयोगः स्यात्। अथवा तदेव ततः परम् आदिवृद्धिरपि तत्र भवेत् खलु। पौन्नः इति पौन्नः इति अनिष्टः प्रयोगः स्यात्। प्रयोगस्तु कः अपेक्षितः? पौंस्नः इत्येव प्रयोगः अपेक्षितः। अतः एव उक्तवान् उभाभ्यामपि नै प्रत्ययस्यैव विधौ तु पुंसः सकारस्य संयोगान्तलोपे पुन्न इति स्यादिति भावः। अतः प्रकृते स्नय इति प्रत्ययः पृथक्तया कृतः, यत्र च सकारनिवेशः अपि कृतः, येन पौंस्नः इत्यस्य रूपस्यापि अन्वाख्यानं भवतु, रूपसिद्धिः जायेत इति। एवं किल। अग्रे कश्चन विचारः अत्र अस्ति उच्यमानः इति कथयति। तत्र वत्यर्थेन इति सिद्धान्तपरकं वचनम् एतत् कथयन् अस्ति। किं वत्यर्थेन भवति इति तत्र एकं सूत्रं वर्तते, तेन तुल्यं क्रिया चेद्वतिः। पञ्चमाध्यायस्य प्रथमपादस्य 15-शततमं तत्सूत्रं भवति। समीचीनं। 51115 समीचीनं। तर्हि तदपि सूत्रं धान्यानां भवने क्षेत्रे खञ् इत्यतः पूर्वमन्त्रः भवति खलु। अतः तेन सूत्रेण अपि अर्थः यः उक्तः, नाम एकस्मिन् अर्थे कश्चन विशिष्टः प्रत्ययः उक्तः। किं तेन तुल्यं क्रिया चेद्वतिः इति, नाम वतिप्रत्ययः भवतु कस्मिन् अर्थे गम्यमाने? तेन तुल्यं क्रिया इति अर्थे गम्यमाने। तर्हि तेन तुल्यं क्रिया इति तस्मिन् सूत्रे यः अर्थः उक्तः वर्तते, सः अर्थः सः अर्थः धान्यानां भवने क्षेत्रे खञ् इत्यतः पूर्वमेव अन्तर्भवति इति कृत्वा अस्मिन् अर्थे गम्यमाने अपि स्त्रीशब्दात् नै प्रत्ययः, पुंसशब्दात् च स्नै प्रत्ययः स्यात् खलु। एवं खलु। तथा चेत् तेन तुल्यम् इत्यस्मिन् अर्थे स्त्रैणः अथवा स्त्रैणम् इत्येव रूपं स्यात्। तेन तुल्यम् इत्यस्मिन् अर्थे अपि तत्र पौंस्नः अथवा पौंस्नम् इत्येव रूपं स्यात्, परन्तु तत्तु रूपं नापेक्षितं। रूपमपेक्षितं वतिप्रत्ययान्तमेव, स्त्रीवत् पुंवत् इत्येवं रीत्या। अतः एतादृशजिज्ञासायां जातायां तत्र स्पष्टीकरणं क्रियमाणं वर्तते। नाम किं रूपं साधु, नाम तेन तुल्यं क्रिया इत्यादि, तेन तुल्यं क्रिया चेत् इत्यस्मिन् अर्थे कः प्रयोगः साधुः, नाम वतिप्रत्ययः तत्र कर्तव्यः वा अथवा नै स्नै इति प्रत्ययः वा तत्र कर्तव्यः इति विवक्षायां जातायां तत्र तदेव तत्सम्बद्धमेव विवरणम् अग्रे कथयन् अस्ति। किं कथयति? तेन तुल्यं क्रिया चेद्वतिः इति वतिप्रत्ययः वक्ष्यते, नाम अग्रे वक्ष्यते। क्व वक्ष्यते तस्य च स्थानं मया भवतां कृते उक्तमेव। पञ्चमाध्यायस्य प्रथमस्य पादस्य 15-शततमं तत्सूत्रं भवति इत्युक्तमेव। एवं किल। तस्यार्थे वतिप्रत्ययस्य अर्थे, तस्य अर्थः कः? तेन तुल्यं क्रिया चेत् इति अर्थे गम्यमाने स्त्रीपुंसाभ्यां नै स्नयौ न भवतः इत्यर्थः। कस्य मूले यद्वचनम् उक्तं, किमुक्तं? वत्यर्थेन इति। कुतः इत्यतः आह, नाम किमर्थं न भवति चेत् तत्र उच्यते स्त्रीपुंवच्च इति ज्ञापकात्। मूले उक्तं खलु स्त्रीपुंवच्च इति ज्ञापकात्। सूत्रकारस्य स्वकीयः स्वयं कृतः अयं प्रयोगः अस्ति भोः।
स्त्री पुंवच्च तत्र स्त्री पुंसा तुल्यत्वं भजते, नाम तेन तुल्यं क्रिया चेत् तेन तुल्यम् इत्यस्मिन् अर्थे तत्र सूत्रकारेण पुंवत् इति अर्थः कृतः, पुंवत् इति वतिप्रत्ययान्तः प्रयोगः कृतः वर्तते। यदि अत्रापि पुंस् इत्यस्मात् शब्दात् तेन तुल्यम् इत्याद्यर्थे तत्र स्नै प्रत्ययः एव अपेक्षितः स्यात्, तर्हि सूत्रकारः पुंवत् इति प्रयोगं न करोति स्म, परन्तु स्त्री पौंस्नः इति अथवा स्त्री पौंस्ना, स्त्री पौंस्ना नै स्नैकक् नै स्नैकक् इत्यादिना वार्तिकेन तत्र ण्यन्तस्य प्रयोगः स्यात्। स्त्री पौंस्नी इति सूत्रं करोति स्म, परन्तु अस्माभिः तत्र प्रायः एकशेषप्रकरणे इदं सूत्रं पठितं। स्त्री पुंवच्च तत्र वा अथवा अन्यत्र वा अथवा न पठितम् एतावता न, तत्र तु पुमान् स्त्रिया इत्येव पठितम्, एवं किल। पठितम् एतत् सूत्रं पूर्वं। शेषः एकशेषे एव, वृद्धो यूना तल्लक्षणं, वृद्धो यूना इति सर्वं स्त्रीयूना, स्त्री वृद्धा यूना सह शिष्यते इति सत्यं पठितं। यूना सहोक्तो वृद्धा स्त्री शिष्यते, तदर्थश्च पुंवत्, गार्गी च गार्ग्यायणो च गर्गाः इति सत्यं रूपं सूत्रं पठितं। तर्हि अस्मिन् सूत्रे तत्र कथं स्त्री पुंवच्च पुंवत् इति प्रयोगः कथं कृतः, तेन तुल्यमिति इति अर्थः तत्र अस्ति एव खलु, तथापि वतिप्रत्ययं करोति, कुतः तत्र स्नै प्रत्ययः न कृतः इति चेत् सूत्रकारस्य एतन्निर्देशम् एव पुरस्कृत्य तत्र पुंसशब्दात् स्नै अथवा स्त्रीशब्दात् नै प्रत्ययः तेन तुल्यम् इति अस्मिन् अर्थे न भवति, स्यात् सः अर्थः धान्यानां भवने क्षेत्रे खञ् इत्यतः पूर्वं पठितः, एवं खलु। तदेव इदानीं व्याख्यातारं पश्यन्तु, कुतः इति चेत् स्त्री पुंवच्च इति ज्ञापकादिति अग्रे कथयति। अन्यथा पुंवदिति निर्देशः अनुपपन्नः स्यात् इति भावः। तदेव नाम तस्मिन् सूत्रे पुंवत् इति निर्देशः एव तर्हि न स्यात्, असाधुत्वं तस्य प्रयोगस्य स्यात्, परन्तु तथा नास्ति। कुतः? यतः तत्र ऋषिवचनं तत्र प्रमाणं भवति, तस्य तेन निर्देशः यः कृतः पुंसशब्दात् तत्र भवनात् प्रागर्थेषु विद्यमानेषु तेन तुल्यम् इत्यस्मिन् अर्थे तत्र वतिप्रत्ययः एव विहितः, न तु स्नै प्रत्ययः विहितः। अतः अत्र तेन तुल्यम् इत्यस्मिन् अर्थे स्नै न, अपि तु वतिप्रत्ययः एव कर्तव्यः, तेन पुंवत् इति रूपं सिद्धं भवति। अपि च तत्र स्त्रीवत्, स्त्रीशब्दादपि तेन तुल्यमिति शब्दे इति अर्थे गम्यमाने तत्र नै इति न भवति, परन्तु वत् इत्येव प्रत्ययः भवति इत्यर्थः। समीचीनम्। अग्रे कथयति, न च पुंवत् इति निर्देशः पुंसशब्दात् वत्यर्थे स्नयभावं ज्ञापयेत्। स्नयः अभावः, स्नयभावः, तं स्नयभावं ज्ञापयेत् इति। नाम तत्र शङ्का क्रियते, भोः सूत्रकारेण तु पुंवत् इत्येव खलु प्रयोगः कृतः वर्तते, स्त्रीवत् इति प्रयोगः क्व कृतः वर्तते वा न वा? यतः मूले उदाहरणद्वयं दत्तम् अस्ति खलु, स्त्रीवत् पुंवत् इत्येवं रीत्या उदाहरणद्वयम् उपस्थापितं वर्तते। तर्हि तत्र निर्देशे तु पुंवत् इत्येव अस्ति, क्व स्त्री पुंवच्च, तत्र स्त्रीवत् इति प्रयोगः नास्ति। अतः स्त्रीशब्दविषये अपि स्त्री पुंवच्च इत्यत्र पुंवत् इति तत्र प्रयोगः कथं निर्देशः अथवा ज्ञापकभूतः भवति। पुंसशब्दविषये तु अङ्गीकुर्मः, तेन तुल्यम् इत्यस्मिन् अर्थे स्मै न भविष्यति, अपि तु तत्र
वति प्रत्ययः एव भविष्यति, वति इत्यस्य वत् इति अवशिष्यते। परन्तु स्त्रीविषये कथं? तत्र तु स्त्रीवत् इति न प्रयुक्तं, स्त्रीवत् इति यदि प्रयुक्तं स्यात् क्वचित् तर्हि सः निर्देशः अत्र स्वीकर्तुं शक्यते खलु। अतः तादृशीं शङ्कामादाय अत्र कश्चन पक्षः व्याख्यात्रा उत्थाप्यमानः वर्तते। तत् पश्यन्तु। न च पुंवदिति निर्देशः पुंसशब्दात् वत्यर्थे स्नयभावं ज्ञापयेत् इति खलु। पुंसशब्दात् वत्यर्थे स्नय अभावं ज्ञापयेत्। नाम तदेव पुंसशब्दादेव वत्यर्थे स्नयः अभावं ज्ञापयेत्, न तु स्त्रीशब्दात् नयभावमपि इति वाच्यं। नाम पुंवत् इति निर्देशः पुंस इति शब्दादेव स्नयः अभावं ज्ञापयेत्, वति प्रत्ययस्य च प्रवृत्तिं ज्ञापयेत्, परन्तु स्त्रीशब्दविषये न ज्ञापयेत् इति न वक्तव्यं। नाम एतादृशी शङ्का यदि भवतः पूर्वपक्षिणः जायमाना अस्ति तर्हि सा शङ्का उत्तमा एव, सम्यगेव भवता उक्तं, परन्तु तथा न शङ्कनीयं। स्त्रीवत् इत्येव प्रयोगः तत्र अपेक्षितः वर्तते। कथं तत् प्रतिपादनीयं खलु। अतः पूर्वपक्षिणः कृते समाधानत्वेन अग्रे प्रतिपाद्यमानं वर्तते। कथयति नाम इति न वाच्यम्। एतावत्पर्यन्तं यः पक्षः स्थापितः सः अस्माभिः अवगतः। तदनन्तरं तस्य समाधानं पश्यन्तु किमुच्यते। नै स्नयोः एकसूत्रोपात्ततया, नाम नै इति प्रत्ययः, स्नै इति च प्रत्ययः एकस्मिन् एव सूत्रे उपात्तः वर्तते, नाम गृहीतः वर्तते। इतोपि सरलतया कथयामि, पठितः वर्तते। एतत् प्रत्ययद्वयम् एकस्मिन्नेव सूत्रे पठितं वर्तते। समीचीनं। तदेव कथयति। नै स्नयोः एकसूत्रोपात्ततया वत्यर्थे, नाम वति इति प्रत्ययस्य अर्थे, तस्य अर्थः कः, तेन तुल्यम् इत्याद्यर्थः यः वर्तते। वत्यर्थे स्नयभावे ज्ञापिते सति, एवं खलु। स्त्रीशब्दात् नयभावस्यापि लाभात्, नाम प्रकृते वत्यर्थे गम्यमाने स्नयः अभावः ज्ञापितः खलु। केन? स्त्रीपुंवत् च इत्यत्र पुंवत् इत्यनेन एव निर्देशेन, एवं खलु। परन्तु प्रकृते तु स्नय इति प्रत्ययः अपि वर्तते, तेन सह नै इति प्रत्ययः अपि पठितः वर्तते। किञ्च एकस्मिन् एव सूत्रे प्रत्ययद्वयमपि अत्र पठितं वर्तते। समीचीनम्। अतः स्नयभावे ज्ञापिते सति स्त्रीशब्दात् नयभावस्यापि लाभात्, नाम तत्र पुंस इति शब्दात् स्नयप्रत्ययस्य अभावः ज्ञापितः स्यान्नाम पुंवत् इत्यादि निर्देशेन, परन्तु तत्र स्नै शब्देन सह साहचर्यं वर्तते। कस्य? नै प्रत्ययस्यापि। अतः सः निर्देशः अत्र स्नै इति प्रत्ययेन सह, नाम अपरः यः प्रत्ययः सूत्रे पठितः वर्तते नै, सः साहचर्यवशात् सः प्रत्ययः अपि एतं निर्देशं गृह्णाति इत्यर्थः। अतः किं कथयति? स्त्रीशब्दात् नयभावस्यापि, नाम नयः अभावस्यापि लाभात्, लाभात् नाम प्राप्तेः, ज्ञापकस्य सामान्यापेक्षत्वात् इति। नाम ज्ञापकं यद् वर्तते तत् सामान्यतया उभयत्रापि प्रवर्तते। यथा स्नै प्रवर्तते तद्वत् नै अपि प्रवर्तते इति, एवं खलु। नाम ज्ञापकं यद् वर्तते तद् यस्मिन् क्षेत्रे यस्य विषयस्य कृते ज्ञापकं भवति तत्र विद्यमानः तत्सदृशः अन्यः अपि यदि कोऽपि वर्तते तस्य अपि व्यवस्थां सः तद्वदेव करोति इत्यर्थः। अस्तु, एवं यदि अस्ति तर्हि अत्र प्रमाणं किं? तत्र उच्यते तदुक्तं भाष्ये योगापेक्षं ज्ञापकम् इति। तत्र बहुगणवतुडतिसंख्या इति सूत्रे भाष्ये इदम् उच्यते। अन्ते भवन्तः भाष्यमुद्घाट्य यदि पश्यन्ति तत्र इदं वचनं लभ्यते। योगापेक्षं ज्ञापकं। योगापेक्षं तत्र योगशब्दस्य विषये भट्टनागेशेन तत्र बहुविधैः प्रमाणैः अपि च सुदीर्घया चर्चया योगः तत्र योगशब्देन तत्र लक्ष्यं गृहीतं वर्तते। नाम लक्ष्यं नाम उदाहरणम्। उदाहरणापेक्षं ज्ञापकं भवति इति।
तत्र अभिप्रायः एतस्य वचनस्य भवति नाम योगापेक्षं नाम योगस्य अपेक्षां करोति कः ज्ञापकम् इति अथवा ज्ञापकं यद् भवति तद् लक्ष्यानुसारं तत्र तत्र तस्य प्रवृत्तिः भवति इत्यर्थः। तर्हि अत्र योगः कः वर्तते नाम लक्ष्यं किं वर्तते लक्ष्यं तत्र अस्माकं पुंवत् इत्यपि वर्तते स्त्रीवत् इत्यपि वर्तते समीचीनं। तत्र तेन तुल्यं क्रिया इत्यस्मिन् अर्थे क्वापि स्त्रैणः इति प्रयोगः न दृश्यते वाङ्मये परन्तु स्त्रीवत् इत्येव प्रयोगः दृश्यते। अतः प्रकृते यज्ञापकम् अस्माभिः अत्र स्वीकृतं वर्तते कस्य सूत्रस्य प्रवृत्त्या स्त्री पुंवच्च इत्यस्मिन् सूत्रे पुंसशब्दात् स्नै प्रत्ययः न भवति तेन तुल्यम् इत्यस्मिन् अर्थे परन्तु वति इत्येव प्रत्ययः भवति। अतः तेन ज्ञापकेन पुंस्नः इति प्रयोगः तत्र वत्यर्थे न विधातव्यः परन्तु पुंवति इत्येव प्रयोगः विधातव्यः इति यद् ज्ञापकं वर्तते तज्ज्ञापकं तस्य स्नयः समीपे एकस्मिन्नेव सूत्रे यः अन्यः प्रत्ययः पठितः वर्तते नै तस्य सन्दर्भे अपि नाम स्त्रीशब्दादेव नै प्रत्ययः विहितः तस्य सन्दर्भे अपि एतद् ज्ञापकं तत्र सामान्यत्वात् प्रवर्तते एव। कुतः यतः एकं कारणं तु तेन सह तस्य साहचर्यं वर्तते तत्तत् अर्थे एव तेन स्त्रीशब्दादपि प्रत्ययः भवति प्रत्ययः किञ्चित् भिन्नः वर्तते नै प्रत्ययः वर्तते परन्तु प्रकृते एकस्य शब्दस्य कृते एकस्मिन्नेव सूत्रे एकस्य शब्दस्य कृते यद् ज्ञापकं प्रवृत्तं तद् लक्ष्यानुरोधेन तत्र विद्यमानस्य अन्यस्य प्रत्ययस्य विषये अपि प्रवर्तते इत्यर्थः समीचीनम्। अतः केवलस्य पुंसशब्दस्य विषये एव इदं ज्ञापकं भवति इति न परन्तु तत् समीपे पठितः यः अन्यः प्रत्ययः नै इति तस्य सन्दर्भे अपि इदं ज्ञापकं भवति। योगापेक्षं ज्ञापकं नाम लक्ष्यानुसारं ज्ञापकस्य प्रवृत्तिः इति न्यायम् आश्रित्य भाष्यवचनं च आश्रित्य लक्ष्यानुरोधेन अत्र स्त्रीवत् इत्येव उदाहरणं वतिप्रत्ययान्तं साध्यते न तु अत्र नै प्रत्ययः तेन तुल्यम् इत्यस्मिन् अर्थे भवति इत्यर्थः समीचीनम्। इति अस्ति कश्चन विशेषः स्त्रीवत् पुंवत् इत्यनयोः शब्दयोः। अतः प्रकृते एवं रीत्या समन्वयनं भवति कर्तव्यम् इति एतावान् विशेषः एतत् सूत्रगतः भवति। किं सूत्रगतः तदेव स्त्रीपुंसाभ्यां नै स्नयुं भवनात् इति। अतः इतः परम् अस्माभिः किं किं स्मर्तव्यं वर्तते तदेव अयमर्थः भवनात् पूर्वं यदि अस्ति तत्र च तस्मिन् अर्थे अस्माभिः यदि प्रत्ययः कर्तव्यः तर्हि नै अपि च स्नै परन्तु काभ्यां शब्दाभ्यां कयोः शब्दयोः कृते एषा व्यवस्था स्त्री अपि च पुंस अनयोः शब्दयोः कृते एव एषा व्यवस्था भवति समीचीनम्। आम् तेन तुल्यं क्रिया इत्यादिषु तु किञ्चित् जागरूकैः भाव्यं तत्र अयं निर्देशोऽपि स्मर्तव्यः तत्र स्त्रीवत् अथवा पुंवत् इत्येव रूपं भवति। अन्यः कश्चन निर्देशः अथवा अन्यः कश्चन विशेषः स्त्रीपुंस अनयोः शब्दविषये यदि अग्रे आगमिष्यति तर्हि तत्रैव द्रक्ष्यामः। सद्यः तु नेत्रे निमील्य बुद्धौ इदमेव स्थापयन्तु धान्यानां भवने क्षेत्रे खञ् इत्यतः पूर्वं विद्यमानाः सन्ति ये अर्थाः तेषु अर्थेषु स्नै अपि च नै इत्येव प्रत्ययः भवति वत्यर्थं विहाय इत्यर्थः समीचीनं भवतु। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। साक्षात् अष्टाध्याय्यां यथा अग्रिमं सूत्रं पठितं वर्तते तदेव सूत्रम् अत्रापि उच्यमानं वर्तते। सूत्रं भवत्येवं द्विगोर्लुगनपत्ये इति सूत्रस्य पदच्छेदः द्रष्टव्यः। द्विगोः षष्ठीविभक्तेः एकवचनं भवति द्विगु
इति शब्दस्य द्विगुश्च कः इति समासप्रकरणे अस्माभिः विस्तरेण पठितं। संख्या पूर्वो द्विगुः तद्धितोत्तरपदसमाहारे च इति तत्सम्बद्धं सूत्रद्वयम् अस्माभिः अन्यानि अपि तत्सम्बद्धानि सूत्राणि वार्तिकानि च सर्वाणि पठितानि सन्ति। अतः अत्र तत्तदपेक्षानुसारं ते पठिताः नियमाः अपि पुनः उपस्थिताः भविष्यन्ति। अस्माकं पठितस्य विषयस्य आवर्तनमपि भविष्यति द्विगुसम्बद्धस्य। किञ्च अत्र कः नियमः तद्धितेषु उच्यमानः वर्तते तस्यापि अस्माकं ज्ञानं भविष्यति। ततः अग्रिमं पदं भवति लुक् इति। लुक् इति प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। ततः परं तत्र अग्रिमं पदम् अन्तिमं च भवति अनपत्ये। अनपत्येति सप्तमीविभक्तेः एकवचनं भवति। तत्र न अपत्यम् अनपत्यम् एवं रीत्या विगृह्यते तत्पुरुषसमासेन। तस्य अनपत्य इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तमिदं भवति अनपत्ये इति। प्राग्दीव्यतोण् इत्यतः प्राग्दीव्यतः इति अनुवर्तते। तत्र गतसूत्रे तु दीव्यतः इत्यस्य अनुवर्तनं कुतः न जातं, यतः तत्र विशेषेण तत्र अवधिः उक्ता आसीत्, नाम अवधिः उक्तः आसीत्, नाम एतावत्पर्यन्तं तद् भविष्यति। तत्र भवनात् इति साक्षादेव उक्तं, धान्यानां भवनात् इति। अतः तत्र दीव्यतः इत्यस्य अपेक्षा एव नास्ति। कुतः? यतः धान्यानां भवने क्षेत्रे कञ् इत्यतः पूर्वमेव तत्र दीव्यतीयाः अपि अर्थाः अन्तर्भवन्ति। अतः तस्य पदस्य अत्र नाम प्राग्दीव्यतीयाः अपि अर्थाः तत्र अन्तर्भवन्ति। अतः तस्य पदस्य तत्र अनुवृत्तेः अपेक्षा नास्ति। प्रकृते तु प्राग्दीव्यतोण् इत्यतः प्राग्दीव्यतः इति अनुवर्तते एव। ततः ज्ञाप्रातिपदिकात् प्रत्ययः। किञ्च गतसूत्रात् भवनात् इति अत्र नानुवर्तते। कुतः? व्याख्यानात्। सा व्यवस्था केवलयोः स्त्रीपुंसयोः कृते एव वर्तते। एवं किल? अतः एवं तत्र विशेषः अस्माभिः ज्ञातव्यः। भवतु, पदच्छेदः दृष्टः, अनुवृत्त्यादि सामान्येन विचारितम्। इदानीम् अग्रे व्याख्यातारम् अनुसरामः। सः किं कथयति? द्विगोः इति हेतुत्वसम्बन्धे षष्ठी इति। स्थानषष्ठी नास्ति, परन्तु हेतुत्वसम्बन्धे षष्ठी वर्तते। हेतुः नाम कारणम् एवं खलु। तद्धेतुत्वसम्बन्धे अत्र षष्ठी विद्यमाना वर्तते। क्व द्विगोः इत्यत्र सा च षष्ठीशेषे इत्यनेन सूत्रेण सम्भवत्येव, नास्ति क्लेशः। अग्रे गच्छामः। लुक्श्रवणात् प्रत्ययस्य इत्युपस्थितम् इति। लुक् अस्ति खलु, द्विगोः लुक् इति। तर्हि तस्य श्रवणेन एव प्रत्ययस्य इति उपस्थितं भवति। यतः लुक् प्रत्ययस्य विधीयते, प्रायशः प्रत्ययस्य विधीयते। अतः प्रकृते लुक् इति श्रवणेन प्रत्ययस्य, नाम कस्य लुक् भवति? प्रत्ययस्य लुक् भवति। अतः तस्य उपस्थितिः जाता। कथयति? प्रत्ययस्य अदर्शनस्य एव लुक्त्वात् इति। नाम प्रत्ययादर्शनस्य एव लुक्त्वात्। आम्, एतेन तु दार्ढ्येन उक्तम्। अतः इदानीं पूर्वपङ्क्तौ मया यत् प्रायशः इति पदं प्रयुक्तं तदपि अपसारयन्तु। नाम प्रत्ययस्य यद् अदर्शनं वर्तते तस्य अदर्शनस्य एव लुक्त्वात्, तस्य अदर्शनस्य एव तत्र लुक् संज्ञा विहिता वर्तते। एवं खलु। प्रत्ययस्य लुक्ष्लुलुपः इति सूत्रेण तच्च अस्माभिः पूर्वं, सा च व्यवस्था अस्माभिः पूर्वं पठितैव। अतः लुक्श्रवणेन प्रकृते प्रत्ययः अपि उपस्थितः भवति। नाम कस्य लुक् इति आकाङ्क्षायां प्रत्ययस्य इत्यपि उपस्थितं भवत्येव इत्यर्थः। समीचीनम्। अग्रे कथयति तथा च द्विगुनिमित्तस्य प्रत्ययस्य लुगिति लभ्यते इति। नाम द्विगुनिमित्त
द्विगुनिमित्तस्य नाम तदेव द्विग्वर्थं निमित्तरूपः यः प्रत्ययः तादृशस्य प्रत्ययस्य लुक् भवति इति अर्थः लभ्यते। तच्च उदाहरणेषु स्पष्टीभविष्यति इतोपि। अपि च मूले अपि अर्थः सूत्रार्थः अस्माभिः अग्रे पठनीयः अस्ति। अग्रे कथयति द्विगुनिमित्तश्च प्रत्ययः तद्धितः एव भवति। समीचीनं। कुतः? तद्धितार्थे इति विधानात्। तद्धितार्थोत्तरपदसमाहारे च। तद्धितार्थे तत्र द्विगुरपि खलु पठितः अस्माभिः। पञ्चकवधनः इत्यादिषु अस्माभिः विस्तरेण पठितं खलु तत्पुरुषे। अतः कथयति द्विगुनिमित्तश्च प्रत्ययः यः भवति सः केवलः तद्धितः एव भवति तद्धितार्थे विषये तद्विधानात्। समीचीनम्। ततश्च द्विगुनिमित्तस्य तद्धितस्य इति लभ्यते। समीचीनं। नाम द्विगुनिमित्तस्य प्रत्ययस्य तत्रापि द्विगुनिमित्तस्य कीदृशस्य प्रत्ययस्य इत्याकाङ्क्षायां तत्र द्विगुनिमित्तस्य तद्धितस्य एव प्रत्ययस्य इति तत्र अर्थः लभ्यते इत्यर्थः। एवं खलु? नाम द्विगुनिमित्तः सः तद्धितप्रत्ययः एव भवति इति। अस्तु। अग्रे कथयति प्राग्दीव्यतः इत्यनुवृत्तेः प्राग्दीव्यतीयत्वं तद्धितविशेषणं। समीचीनं। नाम तद्धितार्थः यः अत्र लब्धः वर्तते द्विगु निवेशकारणात् तत्र प्राग्दीव्यतीयः इति प्राग्दीव्यतोण् इत्यतः प्राग्दीव्यतः इति यद् अनुवृत्तं पदम् इत्यनुवृत्तेः प्राग्दीव्यतीयत्वं नाम तत्र यत् प्राग्दीव्यतीयत्वं यद् वर्तते प्राग्दीव्यतीयत्वं किं वर्तते नाम तदेव प्राग्दीव्यतीयेषु विद्यमानेषु ये विद्यमानाः ये सन्ति अर्थाः ते अर्थाः इत्यर्थः। तत्तदर्थत्वम् इत्यर्थः। तत्तदर्थवत्वम् इत्यर्थः। तद्धितविशेषणं नाम प्राग्दीव्यतीयः इति तद्धितविशेषणं नाम तद्धित इति अर्थः यः लब्धः वर्तते तस्य विशेषणं भवति इत्यर्थः। किमर्थमिदं सर्वमपि उच्यमानं वर्तते? यत् मूले यः सूत्रार्थः उक्तः वर्तते तस्य स्पष्टता स्यात् किं किं पदं कथं कथं कुतो वा लब्धम् इति एतदर्थम् इदं व्याख्यात्रा बोध्यमानं वर्तते। समीचीनम्। अन्यदपि अत्र ज्ञातव्यं किं नाम सूत्रार्थं कर्तुम् अन्योपि अत्र कश्चन विषयः ज्ञातव्यः। कोऽसौ विषयः? कथयति अग्रे गोत्रे लुगचित्युत्तरसूत्रे। समीचीनं। तत्र द्विगोर्लुगनपत्ये अष्टाध्याय्यां साक्षात् अग्रिमं सूत्रं भवति। साक्षात् अव्यवहितमेव अग्रिमं सूत्रं भवति। किं? गोत्रे लुगचि। समीचीनं। तत्र तस्मिन् उत्तरसूत्रे अचि इति सप्तम्यन्तं वर्तते। अतः कथयति अग्रे उत्तरसूत्रे अचीति सप्तम्यन्तस्य गोत्रविशेषणतया एवं खलु तदादिविधिः इति। एवं किल? नाम तत्र गोत्रे अलुक् अचि तत्र गोत्रशब्देन सह विशेषविशेषणभावद्वारा तत्र तदादिविधिः प्राप्यते। कुतः? यतः सप्तम्यन्तं पदं भवति। तदन्तविधेः अपवादविधिः यस्मिन् विधिस्तदादावल्ग्रहणे असकृत अस्माभिः श्रुतः अस्ति सः विधिः। अतः तस्य विधेः अत्र प्रवृत्तिः भवति। समीचीनं। तदा कथयति अग्रे नाम तत्र अचि इत्यनेन कः अर्थः सम्पद्यते तद् कथयन्नस्ति। अजादौ इत्यर्थकम् अचि इति पदम् इह अपकृष्यते। अतः तदादि विध्यर्थसम्पन्नः तत्र सम्पन्नं तत्र अचि इति यत् पदं वर्तते येन अजादौ इति अर्थः तस्मिन् सूत्रे नाम अग्रिमे सूत्रे बोध्यते। अतः तादृशतदादि विध्यर्थसम्पन्नम् अजादौ इति पदं कथयति अजादौ इत्यर्थकम् अचि इति पदम् इह अपकृष्यते। तस्य अत्र अपकर्षणं क्रियते। समीचीनं। पूर्वम् इदमपि अस्माभिः असकृत् श्रुतं। गतसूत्रेभ्यः यस्य अनुवर्तनं भवति गतसूत्रेभ्यः येषां पदानां स्वीकारः भवति सूत्रस्य अर्थपूर्णाय तानि पदानि अनुवृत्तिशब्दवाच्यानि नाम
सा अनुवृत्तिः इत्युच्यते। परन्तु अग्रे विद्यमानात् सूत्रात् यदि गतसूत्रं प्रति कस्यचित् शब्दस्य कस्यचित् सूत्रस्य वा सूत्रस्य एकदेशस्य वा सूत्रस्य कस्यचित् पदस्य यदि स्वीकारः क्रियते तर्हि तद् अपकर्षणम् इत्युच्यते। अपकृष्टिः अथवा अपकृष्टिः अथवा अपकर्षणमिति। गतसूत्रेभ्यः आगतानां व्यवहारः अनुवर्तनं, अग्रे विद्यमानेभ्यः सूत्रेभ्यः गतसूत्रं प्रति कस्यचित् तत्र पदस्य स्वीकारः अपकर्षणम् इत्युच्यते। समीचीनं। समानः एव विषयः, परन्तु पदानाम् आगमनक्रमः विपरीतः वर्तते। गतसूत्रेभ्यः आगतानि पदानि अनुवृत्तिपदवाच्यानि, पुरतः विद्यमानात् सूत्रेभ्यः स्वीक्रियमाणानि पदानि अपकर्षणपदवाच्यानि इति तत्र तत्र उक्तमेव, तथापि अत्र संक्षेपेण स्पष्टतार्थम् उच्यते तावदेव। समीचीनम्। अग्रे कथयति, तच्च षष्ठ्या विपरिणतं तद्धितविशेषणं। तत्र अत्र षष्ठ्या तस्य विपरिणामं स्वीकृत्य अत्र तस्य स्वीकारः भवति इत्यर्थः। षष्ठ्या विपरिणतं तद्धितविशेषणं नाम तद्धितस्य विशेषणं तद्भवति इत्यर्थः। तत्र सप्तम्यन्तं वर्तते, परन्तु अत्र तस्य अपकर्षणं षष्ठ्यन्ततया स्वीक्रियते। किमर्थं? व्याख्यानात्। व्याख्यानं कुतः? लक्ष्यानुरोधात्। समीचीनम्। अस्तु। तदाह किमाह अधुना सूत्रार्थः द्रष्टव्यः। द्विगोर्निमित्तमित्यादिना पश्यन्तु मूलसूत्रार्थं। द्विगोः निमित्तं यः तद्धितः अजादिः अनपत्यार्थः। समीचीनं। प्राग्दीव्यतीयः तस्य लुक् स्यात्। अनपत्यार्थः इति अर्थः कुतः लब्धः? तत्तु सूत्रे एव अस्ति। अनपत्ये इत्युक्तं तत्तु सूत्रे एव अस्ति। पुनः पश्यन्तु। द्विगोः निमित्तं नाम द्विगुसमासाय निमित्तभूतं यः तद्धितः, निमित्तमिति नपुंसकलिङ्गे एव प्रयुज्यते, नित्यनपुंसकतया तस्य प्रयोगः भवति। स्यात् नाम तद्धितशब्दः पुंलिङ्गे। समीचीनम्। अतः द्विगोः निमित्तं यः तद्धितः नाम यः तद्धितप्रत्ययः, तत्रापि कीदृशः सः? अजादिः। समीचीनं। पुनश्च कीदृशः? अनपत्यार्थः। अपत्यार्थः न सः स्यात्। अपत्यार्थकः सः अजादिप्रत्ययः तद्धितः न स्यात्। अनपत्यार्थः एव सः स्यात्। कथयति अनपत्यार्थः पुनः प्राग्दीव्यतीयः सः स्यात् इत्यपि अस्ति। एवं खलु? तेन दीव्यति खनति चेति चितम् इत्यतः अग्रे न स्यात्, प्राग्दीव्यतीयः एव सः स्यात्। एवं खलु? तस्य लुक् स्यात्, तस्य तत्र लुक् भवति इति। समीचीनम्। इति सूत्रार्थः। अधुना वयं तत्र उदाहरणं द्रक्ष्यामः। उदाहरणं वर्तते पञ्चकपाल इति। समीचीनं। तत्र नाम उदाहरणं साधनीयं वर्तते पञ्चकपाल इति। तत्र कथयति अग्रे, संस्कृतं भक्षाः इत्यण्। समीचीनं। तत्र मूले पश्यन्तु, पञ्चसु कपालेषु संस्कृतः पुरोडाशः पञ्चकपालः इति साधनीयं। तर्हि तत्र सूत्रं वर्तते संस्कृतं भक्षाः। चतुर्थाध्यायस्य द्वितीयपादस्य षोडशं सूत्रं भवति। किं तेन उच्यते? तत्सामान्येन श्रोतव्यं। सप्तम्यन्तात् अण् स्यात् संस्कृते अर्थे यत् संस्कृतं भक्षाश्चेत्ते स्युः इति। नाम संस्कृतं नाम परिष्कृतम् इत्यस्मिन् अर्थे तत्र अण् इति प्रत्ययः भवति, परन्तु तत् संस्कृतं नाम यस्य परिष्करणं कृतं वर्तते सः पदार्थः भक्ष्यपदार्थः स्यात्। तस्य भक्षणं जायमानत्वं भक्षणार्थः तस्य पदार्थस्य स्यात्। नाम भक्षणार्थं सः पदार्थः प्रयुज्यमानः स्यात् इत्यर्थः। अतः तत्र
येन प्रत्ययः वक्ष्यते तद्वयम् अग्रे नाम अस्य सूत्रस्य उदाहरणं यद् वर्तते उदाहरणे विशिष्टा चर्चा समग्रापि अस्माभिः श्वस्तनपाठे एव करिष्यते। अद्य तु अस्माभिः तावत् द्विगोर्लुगनपत्ये इत्यस्य सूत्रस्य अर्थः तत्र ज्ञातः तावदेव। उदाहरणे अस्ति काचित् विशिष्टा चर्चा अत्र पुनः प्रत्युदाहरणानि अपि सन्ति तानि सर्वाणि अपि विस्तरेण अग्रिमपाठे पठिष्यन्ते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अपत्याधिकारप्रकरणस्य प्रथमः अयं पाठः अत्र सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।